sun is going to replace the dawn. Let us hear the Supraptham from the mouth of Prophet Vatican, the disciple of Manavalamir. We will hear the first, Kausalya. कौसल्या दुःखजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठनरदार्दूरा कर्तव्यम् दैवमान्निकम् कौसल्या दुःखजा रामपूर्वा सन्ध्या प्रवर्तते उत्तिष्ठनरदार्दूरा कर्तव्यम् दैवमान्निकम् उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु उत्तिष्ठ गोविन्द उत्तिष्ठ गरुडध्वजा उत्तिष्ठ कमलाकान्ता त्रैलोक्यम् मङ्गलम् कुरु मातः समस्त्रगदाम् मधुपेटपादेर्वक्षो विहारिणि मनोहरदिव्यमूर्ते श्री स्वामिने श्रीधरः प्रियदानशीले श्रीवेङ्कटेश सहिते तव सुप्रभातम् तव सुप्रभातमरविन्दलोचने भवतः प्रसन्नमुखचन्द्रमण्डले श्रीशङ्करेन्द्रमनिताभिरक्षिते विरशैलनाथसहिते दयानिधे अस्यादिसत्तर्षयस्तमुपास्य सन्ध्या आकाशसिन्धुकमलानि मनोहराणि आदाय पादयोवर्तयतम् प्रपन्नाः एताद्विदेकरविभो तव सुप्रभातम् पञ्चाननाब्जभवनन्मुखवासवाद्याः त्रैविक्रमादिदयितम् विबुधाः स्तुवन्ति धानापदिः पठतिवादरशुद्धिवारात् एताद्विदेकरविभो तव सुप्रभातम् ईशस्तपुल्लतरसेरुहनारिकेलभोगद्रुमादितमनोहरपालिकानाम् आवादिमन्तमनिलः सह दिव्यगन्धैः एताद्विदेकरविभो तव सुप्रभातम् उन्मेल्यनेत्रयुगमत्तमपञ्चरस्थाः पात्रावशिष्टकदलेपलपायसानि भुक्त्वा सलीलमधकेलिशुकाः पठन्ति एताद्विदेकरविभो तव सुप्रभातम् अन्त्रे प्रकर्षमधुरस्तु मया विपञ्च गायत्र्यनन्दचरितम् तव नारदोऽपि बालासमग्रमसकत्कलचारुरम्यम् एताद्विदेकरविभो तव सुप्रभातम् गङ्गावलेशमकरन्दलतालविद्धशङ्कालकेतनिलदयेत्तादेवनाय निर्यात्युपान्ततलते कमलोदरेभ्यः एताद्विदेकरविभो तव सुप्रभातम् दोषागणेन वरदस्य विमध्यमाने घोषालये कृतयुनन्दनये प्रघोषाः घोषात्कलिम् विददते कुरुहश्च कुम्भाः एताद्विदेकरविभो तव सुप्रभातम् पद्मेशमित्रसुरपत्रगतानि वर्गाः हस्तम् श्रियम् कुवलयस्य निजाङ्कलक्ष्म्या भेदे निजातमिमभिप्रदिते प्रणादम् एताद्विदेकरविभो तव सुप्रभातम् श्रीमन्नभेष्टवरदा किल लोकबन्धो ते श्रीनिवासजगदेकदयैकसिन्धो श्रीदेवदाकः भुजान्तरदिव्यमूर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीस्वामिपुष्करलिकाप्लवनिर्मलाङ्गाः हेयात्युनाहरविञ्चिधनन्दनाद्याः द्वारे वदन्ति वरवेत्रहतोत्तमाङ्गाः श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीधेशदेशकरुणाचलवेङ्कटात्रिनारायणात्रिविषभात्रिविषाद्यमुख्या आद्यात्वदीयवसतेन निलम् वदन्ति श्रीवेङ्कटाचलपते
जलपदे तव सुप्रभातम् देवापराशिवधुरे च कृतानुसंवरक्षाम्बुरातपवमानधनाधिनाथाः बद्धाञ्जलिप्रविदन् निजतीर्थरेधाः श्रीवेङ्कटाचलपते तव सुप्रभातम् धामेषु ते विहकराज मृगाधिराज नागाधिराज गजराज हयाधिराजाः तस्माधिकारमहिमाधिगमर्थयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् ूर्जेन्दवाक्पदिकाप्यदोरिस्वद्भानुकेतुर्विषत्परिषत्प्रधानाः पद्दा सदा सजलमापदिदा सदादाः श्रीवेङ्कटाचलपते तव सुप्रभातम् तत्पादोडिफलितस्फुरितात्तमाङ्गाः स्वर्गापवर्गनिरपेक्षनिजान्तरङ्गाः अल्पाकमाकरया पुरताम् लभन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् तद्वापुराकृतिकलानि निरीक्षमाणाः स्वर्गापवर्गपदवीम् परमाम् श्रयन्तः भक्त्यामनुष्यभुवने महिमाश्रयन्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीभूमिनायकदयादिगुणामृताब्धे देवादिदेव जगदेकधरण्यमूर्ते श्रीमन्ननन्दकरुणादिविरक्षिताङ्घ्रे श्रीवेङ्कटाचलपते तव सुप्रभातम् श्रीमत्पनाभवरुणोत्तमवासुदेव वैकुण्ठमाधवजनार्दनचक्रपाणे श्रीवत्सजन्मकरणाकरपारिजात श्रीवेङ्कटाचलपते तव सुप्रभातम् कन्दर्पदर्पहरसुन्दरदिव्यमूर्ते कान्ताकुजाम्बरहकल्पनलोलदृष्टे कल्याणनिर्मलपुणाकरदिव्यकीर्ते श्रीवेङ्कटाचलपते तव सुप्रभातम् लीलाकृते कपटकोलजम्भवर्ण्यन् स्वामिन् परस्परतमोदर रामचन्द्र तेषाम् धरामयदुरन्दनकल्क्यलोक श्रीवेङ्कटाचलपते तव सुप्रभातम् हेलालवङ्कलदानसुगन्धतीर्थम् दिव्यम् वियत्सलति हेमघटेषुपूर्णम् दत्ताद्यवैदिकदिकामणयः प्रविष्टाः तिष्ठन्ति वेङ्कटपते तव सुप्रभातम् भास्वानुतेजविगजानि सरोरुहाणि सम्पूरयन्ति विरदे प्रभुभाविहङ्गाः श्रीवैष्णवाः सतुरमर्चितमङ्गलास्ते नामाश्रयन्ति नव वेङ्कटसुप्रभातम् ब्रह्मादयः सुरवराः समहर्षयस्ते सन्तस्सनन्दनमुखाः सुरयोगिवर्याः नामान्तिके तव हि मङ्गलवस्तुहस्ताः श्रीवेङ्कटाचलपते तव सुप्रभातम् लक्ष्मीनिवासनिरमध्यपुणेकसिन्धो संसारसागरसमुत्तरणेकदेत वेदान्तवेद्यनिजवैभवभक्तभाग्य श्रीवेङ्कटाचलपते तव सुप्रभातम् चित्तम् वृषाचलपते सुप्रभातम् हे मानवाः प्रतिदिनम् पठितम् प्रवृत्ताः तेषाम् प्रभातसमये स्तुतिरङ्गभाजाम् प्रज्ञाम् परार्थसुलभाम् परमाम् प्रदोगे